है। नमो भगवते वासुदेवाय। वन्दे श्रीकृष्णदेवम् मुरनरकभिदं वेदवेदान्तवेद्यं लोके भक्तिप्रसिद्ध्यै यदुकुलजलधौ प्रादुरासीदपारः। यस्यासीद्रूपमेव त्रिभुवनतरणे भक्तिवच्च स्वतन्त्रम् शास्त्रं रूपं च लोके प्रकटयति मुदा यः स नो भूतिहेतुः। अस्य श्रीमद्भागवताख्यस्तोत्रमन्त्रस्य नारद ऋषिः बृहतीच्छन्दः श्रीकृष्णः परमात्मा देवता ब्रह्मबीजं भक्तिशक्तिः ज्ञानवैराग्ये कीलकम् मम श्रीमद्भगवत्प्रसादसिद्ध्यर्थं पाठे विनियोगः। ॐ नारदर्षये नमः शिरसि बृहतीच्छन्दसे नमः मुखे श्रीकृष्णपरमात्मदेवतायै नमः हृदि ब्रह्मबीजाय नमः गुह्ये हस्तौ प्रक्षाल्य भक्तिशक्तये नमः पादयोः ज्ञानवैराग्यकीलकाय नमः नाभौ श्रीमद्भगवत्प्रसादसिद्ध्यर्थक पाठविनियोगाय नमः सर्वाङ्गे। ॐ क्लां हृदयाय नमः। ॐ क्लीं शिरसे स्वाहा। ॐ क्लूं शिखायै वषट्। ॐ क्लैं कवचाय हुम्। ॐ क्लौं नेत्रत्रयाय वौषट्। ॐ क्लः अस्त्राय फट्। ॐ क्लां अङ्गुष्ठाभ्यां नमः। ॐ क्लीं तर्जनीभ्यां नमः। ॐ क्लूं मध्यमाभ्यां नमः। ॐ क्लैं अनामिकाभ्यां नमः। ॐ क्लौं कनिष्ठिकाभ्यां नमः। ॐ क्लः करतलकरपृष्ठाभ्यां नमः। अथ ध्यानम्। कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभम् नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कंठे च मुक्तावली
गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः अस्ति स्वस्तरुणी कराग्रविगलत् कल्पप्रसूनाप्लुतम् वस्तु प्रस्तुतवेणुनादलहरी निर्वाणनिर्व्याकुलम् स्रस्तस्रस्तनिबद्धनी विविलसत् गोपीसहस्रावृतम् हस्तन्यस्तनतापवर्गमखिलो दारं किशोराकृति कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे पृथासुतम् कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवते तृतीयस्कन्धे अथ सप्तमोऽध्यायः। श्रीशुक उवाच एवं ब्रुवाणं मैत्रेयं द्वैपायनसुतो बुधः प्रीलयन्निव भारत्या विदुरः प्रत्यभाषत। विदुर उवाच ब्रह्मन् कथं भगवतश्चिन्मात्रस्याविकारिणः लीलया चापि युज्यैरन्निर्गुणस्य गुणाः क्रियाः क्रीडायामुद्यमोरभस्य कामश्चिक्रीडिशान्यतः स्वतस्तृप्तस्य च कथं निवृत्तस्य सदान्यतः अस्राक्षीद्भगवान् विश्वं गुणमय्यात्ममायया तया संस्थापयत्येतद्भूयः प्रत्यपि धास्यति देशतः कालतो योऽसावस्था तस्वतोऽन्यतः अविलुप्तावबोधात्मा सयुज्येता जया कथं भगवानेक एवैष सर्वक्षेत्रेष्वस्थितः अमुष्य दुर्भगत्वं वा क्लेशो वा कर्मभिः कुतः एतस्मिन्मे मनो विद्वन् खिद्यते ज्ञानसङ्कटे तन्नः पराणुदविभो कश्मलं मानसं महत्। श्रीशुक उवाच स इत्थं चोदितः क्षत्रा तत्त्वजिज्ञासुना मुनिः प्रत्याह भगवच्चित्तः स्मयन्निवगतस्मयः। मैत्रेय उवाच सेयं भगवतो माया यन्न येन विरुध्यते ईश्वरस्य विमुक्तस्य कार्पण्यमुत बन्धनं यदर्थेन विनामुष्य पुंस आत्मविपर्ययः प्रतीयत उपद्रष्टुः स्वशिरश्छेदनादिकः यथा जले चन्द्रमसः कम्पादिस्तत्कृतो गुणः दृश्यते सन्नपि द्रष्टुरात्मनो नात्मनो गुणः स वै निवृत्तिधर्मेण वासुदेवानुकम्पया भगवद्भक्तियोगेन तिरोधत्ते शनैरिह यदेन्द्रियोपरामोऽथ दृष्ट्रात्मनि परे हरौ विलीयन्ते तदा क्लेशाः संसुप्तस्यैव कृत्स्नशः अशेषसङ्क्लेशशमं विधत्ते गुणानुवाद श्रवणं मुरारेः
कुतः पुनः त्वत्तच्चरणारविन्द पुनस्तच्चरणारविन्द परागसेवा रतिरात्मलब्धा। परागसेवारतिरात्मलब्धा। विदुर उवाच सञ्छिन्नः संशयो मह्यं तव सूक्तासिना विभो उभयत्रापि भगवन्मनो मे सम्प्रधावति साध्वैतद्व्याहृतं विद्वन्नात्ममायायनं हरेः आभात्य पार्थं निर्मूलं विश्वमूलं न यद्बहिः यश्च मूढतमो लोके यश्च बुद्धेः परङ्गतः तावुभौ सुखमेधे ते क्लिश्यत्यन्तरितो जनः रथाभावं विनिश्चित्य प्रतीतस्यापि नात्मनः तां चापि युष्मच्चरणसेवयाहं पराणुदे यत्सेवया भगवतः कूटस्थस्य मधुद्विषः रतिरासो भवेत्तीव्रः पादयोर्व्यसनार्दनः दुरापाहयल्पतपसः सेवा वैकुण्ठवर्त्मसु यत्रोपगीयते नित्यं देवदेवो जनार्दनः सृष्ट्वाग्रे महदादीनि सविकाराण्यनुप्रमात् तेभ्यो विराजमुद्धृत्य तमनुप्राविशद्विभुः यमाहुराद्यं पुरुषं सहस्राङ्घ्रियूरुबाहुकं यत्र विश्व इमे लोकाः सविकासं समासते यस्मिन् दशविधः प्राणः सेन्द्रियार्थेन्द्रियस्त्रिवृत् त्वजेरितो यतो वर्णास्तद्विभूतिर्वदस्वनः मित्रपुत्रैश्च पौत्रैश्च नप्तृभिः सह गोत्रजैः प्रजाविचित्राकृत्यवासनियाभिरुदन्ततं प्रजापतीनां सपतिश्च क्लिरिपेकान् प्रजापतीन् सर्गांश्चैवान् सर्गांश्च मनोन्मन्वन्तरादिपाने तेषामुपि वंशांश्च वंशानुचरितानि च उपर्यदश्च ये लोका भूमिर्मित्रात्मजा सते तेषां संस्थां प्रमाणञ्च भूर्लोकस्य च वर्णज्योतिर्यङ्मानुषदेवानां सरीसृपपतत्रिणां वदनः सर्गसंव्यूहं गार्भस्वेदद्विजोद्भिदां गुणावतारैर्विश्वस्य सर्गस्थित्यप्ययाश्रयं सृजतः श्रीनिवासस्य व्याचक्षोदारविक्रमं वर्णाश्रमविभागांश्च रूपशीलस्वभावतः ऋषीणां जन्मकर्मादिवेदस्य च विकर्षणं यज्ञस्य च वितानानि योगस्य च पथः प्रभो नैष्कर्म्यस्य च साङ्ख्यस्य तन्त्रं वा भगवत्स्मृतं पाखण्डपथवैषम्यं प्रतिलोमनिवेशनं जीवस्य गतयो याश्च यावतीर्गुणकर्मजाः धर्मार्थकाममोक्षाणां निमित्तान्यविरोधतः वार्ताया दण्डनीतेश्च श्रुतस्य च विधिं पृथक् श्राद्धस्य च विधिं ब्रह्मन् पितॄणां सर्गमेव च ग्रहनक्षत्रताराणां कालावयवसंस्थितिं दानस्य तपसो वापि यच्चेष्टापूर्तयोः फलं प्रवासस्तस्य यो धर्मो यश्च पुंस उतापदि येन वा भगवान् स्तुष्येद्धर्मयो निर्जनार्दनः सम्प्रसीदति वा येषामेतदाख्याहि चानघ अनुव्रतानां शिष्याणां पुत्राणां च वदजोत्तमो अनापृष्टमपि ब्रूयुर्गुरवो दीनवत्सलाः तत्त्वानां भगवंस्तेषां कतिधा प्रतिसङ्क्रमः तत्रैमं क उपासीरन् कौस्विदनुशेरते पुरुषस्य च संस्थानं स्वरूपं वा परस्य च ज्ञानं च नैकमं यत्तद्गुरुशिष्य प्रयोजनं निमित्तानि च तस्यः प्रोक्तान्यनघसूरिभिः स्वतो ज्ञानं कुतः पुंसां भक्तिर्वैराग्यमेव वा एतान्मे पृच्छतः प्रश्नान् हरेः कर्मविवित्सया ब्रूहि मेज्ञस्य मित्रत्वादजया नष्टचक्षुषः सर्वे वेदाश्च यज्ञाश्च तपोदानानि चानघ जीवाभयप्रदानस्य न कुर्वीरन् कलामपि श्रीशुक उवाच स इत्थमापृष्टपुराणकल्पः कुरुप्रधानेन मुनिप्रधानः प्रवृद्धहर्षो भगवत्कथायां सञ्चोदितस्तं प्रहसन्निवाह इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे सप्तमोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। अथाष्टमोऽध्यायः। मैत्रेय उवाच सत्सेवनीयो बतपूर्वविशो यल्लोकपालो भगवत्प्रधानो बभूविधेह जितकीर्तिमालां पदे पदे नूतनयश्च भीक्षणं सोऽहं नृणां क्षुल्लसुखाय दुःखं महद्गतानां विरमाय तस्य प्रवर्तये भागवतं पुराणं यदाह साक्षात् भगवान् ऋषिभ्यः आसीनमुर्व्यां भगवन्तमाद्यं सङ्कर्षणं देवमकुण्ठसत्त्वं विवित्सवस्तत्त्वमतः परस्य कुमारमुख्या मुनयोन्वपृच्छन् स्वमेव धिषण्यं बहुमानयन्तं यं वासुदेवाभिधमामनन्ति प्रत्यग्धृताक्षाम्बुजकोशमीषत् उन्मीलयन्तं विबुधोदयाय स्वरधुन्युदारद्रैः सुजटाकलापैरुपस्पृशन्तश्चरणोपधानं पद्मं यदरचन्त्यहिराजकन्याः सप्रेम नानाबलिभिर्वरारथाः मुहुर्गृह्णन्तो वचसानुरागस्खलत्पदेनास्य कृतानि तज्ज्ञाः किरीटसाहस्रमणिप्रवेकप्रद्योतितोद्दामफणासहस्रं प्रोक्तं किलैतद्भगवत्तमेन निवृत्तिधर्माभिरताय तेन सनत्कुमाराय स चाह पृष्टः साङ्ख्यायनाय अङ्गधृतव्रताय
साङ्ख्यायनः पारमहंस्यमुख्यो विवक्षमाणो भगवद्विभूतिः जगादसोऽस्मद्गुरवेन्विताय पराशरायाथ बृहस्पतेश्च प्रोवाच मह्यं सदयालुरुक्तो मुनिः पुलस्तेन पुराणमाद्यं सोऽहं तवैतत्कथयामि वत्स श्रद्धालवे नित्यमनुव्रताय उदाप्लुतं विश्वमिदं तदासीत् यन्निद्रया मीलितदृङ्गमीलयत् अहीन्द्रतल्पेधिशयान एकः कृतक्षणः स्वात्मरतौ निरीहः सोऽन्तःशरीरेऽर्पितभूतसूक्ष्मः कालात्मिकां शक्तिमुदीरयाणः उवास तस्मिन् सलिले पदे स्वे यथा नलोदारुणिरुद्धवीर्यः चतुर्युगानां च सहस्रमप्सु स्वपन्स्वयोदीरितया स्वशक्त्या कालाख्यया सा तत्कर्मतन्त्रो लोकानपीतान् ददृशे स्वदेहे तस्यार्थसूक्ष्माभिनिविष्टदृष्टेरन्तर्गतोऽर्थो रजसा तनीयान् गुणेन कालानुगतेन विद्धः सूष्यंस्तदाभिद्यतनाभिदेशात् सपद्मकोशः सहसोदतिष्ठत्कालेन कर्मप्रतिबोधनेन स्वरोजसा तत्सलिलं विशालं विद्योतयन्नरक एवात्मयोनिः तल्लोकपद्मं स उ एव विष्णुः प्राविविशत् सर्वगुणावभासं तस्मिन् स्वयं वेदमयो विधाता स्वयं भुवं यं स्म वदन्ति सोऽभूत् तस्यां स चाम्भोरुः कर्णिकायामवस्थितो लोकमपश्यमानः परिक्रमन् व्योम्नि विवृत्तनेत्रश्चत्वारलेभेनुदिशं मुखानि तस्माद्युगान्तश्वसनावघूर्ण जलोर्मिचक्रात् सलिलाद् विरूढम् उपाश्रितः कञ्जमुलोकतत्त्वं नात्मानमद्धाविददादिदेवः क एष योऽसावहमब्जपृष्ठ एतत्कुतो वाब्जमनन्यदप्सु अस्ति ह्यतस्ताद् इह किञ्चनैतत् अधिष्ठितं यत्र सतानुभाव्यं स इत्थमुद्वीक्ष्य तदब्जनालनाडीभिरन्तर्जलमाविवेश नारवाग्गतस्तद्खरनालनालनाभिं विचनवंस्तदविन्दताजः तमस्य पारे विदुरात्मस्वर्गं विचनवतो भूत्सु महांस्त्रिणेभिः यो देहभाजां भजमीरयाणः परीक्षिणोत्यायुरजस्य हेतिः ततो निवृत्तोऽप्रतिलब्धकामः स्वधिष्ण्यमासाद्य पुनः स देवः शनिर्जतश्वासनिवृत्तचित्तो न्यशीददारूढसमाधियोगः कालेन सोऽजपुरुषायुषाभिप्रवृत्तयोगेन विरूढबोधः स्वयं तदन्तर्हृदयेव भातमपश्यता पश्यतयन्न पूर्वं मृणालगौरायति शेषभोगपर्यङ्क एकं पुरुषं शयानम् फणातपत्रागतमूर्धरत्नद्युभिर्हतध्वान्तयुगान्ततो ये प्रेक्षां क्षिपन्तं हरितोपलाद्रेः सन्ध्याभ्रनीवेरुरुक्ममूर्ध्नः रत्नो दधारौषधि सौमनस्य वनस्रजो वेणुभुजाङ्घ्रिपाङ्घ्रेः आयामतो विस्तरतस्वमान देहेन लोकत्रयसङ्ग्रहेण विचित्रदिव्याभरणांशुकानां कृतश्रियापाश्रितवेषदेहं पुंसां स्वकामाय विविक्तमार्गैरभ्यर्जितां कामधुगाङ्घ्रिपद्मं प्रदर्शयन्तं कृपया नखेन्दुमयूखभिन्नाङ्गुलिचारुपत्रं मुखेन लोकार्तिहरस्मितेन परिस्फुरत्कुण्डलमण्डितेन शोणायतेनाधरबिम्बभासा प्रत्यर्हयन्तं सुनसेन सुभ्रवा कदम्बकिञ्जल्कपिशङ्गवाससा स्वलङ्कृतं मेखलया नितम्बे हारेण चानन्तधनेन वत्स श्रीवत्सवक्षः स्थलवल्लभेन परार्ध्यकेयूरमणिप्रवेकपर्यस्तदोर्दण्डसहस्रशाखम् अव्यक्तमूलं भुवनाङ्कृपेन्द्र महीन्द्रभोगैरधिवीतवल्शं चराचरौको भगवन्महेन्द्रमहीन्द्रबन्धुं सलिलोपगूढं किरीटसाहस्रहिरण्यशृङ्गमाविर्भवत्कौस्तुभरत्नगर्भं निवीतमाम्नाय मधुव्रतश्रिया स्वकीर्तिमय्या वनमालया हरिं सूर्येन्दुवायवगन्यगमं त्रिधामभिः परिक्रमत्प्राधनिकैर्दुरासदं तर्येव तन्नाविसरस्सरोजमात्मानमम्भश्वसनं वियच्च ददर्शदेवो जगतो विधाता नाथः परं लोकविसर्गदृष्टिः सकर्मबीजं रजसोपरक्तः प्रजाः शिश्रिक्षन्नियदेव दृष्ट्वा अस्तौद्विसर्गाभिमुखस्तमीड्यमव्यक्तवर्त्मन्यभिवेशितात्मा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धेष्टमोऽध्यायः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। अथ नवमोऽध्यायः ब्रह्मोवाच ज्ञातोऽसि मेद्य सुचिरान्ननु देहभाजां न ज्ञायते भगवतो गतिरित्यवद्यं नान्यत्वदस्ति भगवन्नपि तन्न शुद्धं मायागुणव्यतिकराद्यदुरुर्विभासि रूपं यदेतदवबोधरसोदयेन शश्वन्निवृत्ततमसः सदनुग्रहाय आदौ गृहीतमवतारशतैकबीजं यन्नाभिपन्नभवनाधमाविरासं नातः परं परमयद्भवतः स्वरूपमानन्दमात्रमविकल्पमविद्धवर च पश्यामि विश्वसृजमेकमविश्वमात्मन् भूतेन्द्रियात्मकमदस्त उपाश्रितोऽस्मि तद्वा इदं भुवनमङ्गलमङ्गलाय ध्याने स्मनोदर्शितन्त उपासकानां तस्मै नमो भगवते नु विधेम तुभ्यं यो नाद्रितो नरकभाग्भीरसत्प्रसङ्गैः ये तु त्वदीयचरणाम्बुजकोशगन्धं जिघ्रन्ति कर्णविवरैः श्रुतिवातनीतं भक्त्या गृहीतचरणः परया च तेषां नापैषिनाथ हृदयाम्बुरुहात् स्वपुंसां
तावद्भजन्द्रविणगेह सुरन्निमित्तं शोकः स्पृहा परिभवो विपुलश्च लोभः तावन्ममेत्य सदवग्रह आरतिमूलं यावन्नतिङ्घ्रिमभजं प्रवृणीत लोकः दैवेन ते हतधियो भवतः प्रसङ्गात् सर्वाशुभोपशमनाद् विमुखेन्द्रियाये कुर्वन्ति कामसुखलेशलवा यदीना लोभाभिभूतमनसो कुशलानि शश्वत् क्षुत्रिधातुभिरिमा मुहुरर्द्यमानाः शीतोष्णवातवर्षैरितरेतराच्च कामाग्निनाच्युतरुषा च सुदुर्भरेण सम्पश्यतो मन उरुक्रमसीत ते मे यावत् पृथक्त्वमिदमात्मन इन्द्रियार्थमायाबलं भगवतो जन ईश पश्येत् तावन्न संसृतरसो प्रतिसङ्क्रमेत व्यर्थापि दुःखनिवहं वहति क्रियार्था अह्न्याप्रीतार्थकरणानिशि निश्चयाना नानामनोरथधिया क्षणभग्ननिद्राः दैवाः तार्थरचनाऋषयोऽपि देव युष्मत्प्रसङ्गविमुखा इह संसरन्ति त्वं भावयोगपरिभावितहृत्सरोजे आस्ये श्रुते क्षितपथो ननु नाथ पुंसां यद्यद्धियात ऊरुगाय विभावयन्ति तत्तद्वपुः प्रणयसे सदनुग्रहाय नातिप्रसीदति तथोपचितोपचारैराराधितस्वरगणैर्हृदि बद्धकामैः यत्सर्वभूतदयया सदलभ्यजैको नानाजनेष्वहितः सुहृदन्तरात्मा पुंसामतो विविधकर्मभिरध्वराद्यैर्दानेन चोग्रतपसा व्रतचर्यया च आराधनं भगवतस्तव सत्क्रियार्थो धर्मोऽर्पितः कर्हिचिद्ध्रियतेन यत्र शश्वत्स्वरूपमहसैव निपीतभेदमोहाय बोधधिषणाय नमः परस्मै विश्वोद्भवस्थितिलयेषु निमित्तलीला रासाय ते नम इदञ्च क्रिमेश्वराय यस्यावतारगुणकर्मविडम्बनानि नामानि येषु विगमे विवशा गृह्णन्ति तेनैकजन्मशमलं सहसैव हित्वा संयान्त्यपावृतमृतन्तमजं प्रपद्ये यो वा अहञ्च गिरिशश्च विभस्वयञ्च स्थित्यद्भवप्रलयहेतव आत्ममूलं भित्त्वा त्रिपादववृध एक ऊरुप्ररोहस्तस्मै नमो भगवते भुवनद्रुमाय लोको विकर्मनिरतः कुशले प्रमत्तः कर्मण्ययं त्वदुदिते भवदर्चने स्वे यस्तावदस्य बलवानिह जीविताशां सद्यश्चिनत्यनिमिषाय नमोऽस्तु तस्मै यस्माद्विभेम्यहमपि द्विपरार्थधिषण्यमध्यासितस्य कल्लोकनमस्कृतं यत् तेपे तपो बहुसवो वरुरुत्समानस्तस्मै नमो भगवते धीमखाय तुभ्यम् तिर्यं मनुष्यविबुधादिषु जीवयो निःश्वात्मेच्छयात्मकृतसेतुपरीप्सया यः रेमे निरस्तरतिरप्यवरुद्धदेहस्तस्मै नमो भगवते पुरुषोत्तमाय यो विद्ययानुपहतोऽपि दशार्धवृत्त्या निद्रामुवाह जठरीकृतलोकयात्रः अन्तर्जलेः कशिपुष्परशानुकूलाम् अन्तर्जलेः कशिपुष्परशानुकूलां भीमोर्मिमालिनिजनस्य सुखं विवृण्वन्यन्नाभिपद्मभवनादहमासमीड्य लोकत्रयोपकरणो यदनुग्रहेण तस्मै नमस्तोदरस्थभवाय योगो निद्रावसानविकसन्नलिनेक्षणाय सोऽयं समस्तजगतां सुहृदेक आत्मा सत्त्वेन यन्मृडयते भगवान् भगेन तेनैव मे दृशमनुस्पृशताद् यथाहं सृक्ष्यामि पूर्वपदितं प्रणतप्रियोऽसौ एष प्रपन्नवरदो रमयात्मशक्त्या यद्यत् करिष्यति गृहीतगुणावतार तस्मिन् स्वविक्रममिदं सृजतोऽपि चेतो युञ्जीतकर्मशमलं च यथा विजह्यां नाभिहृदाधिकसतोऽम्भसि यस्य पुंसो विज्ञानशक्तिरहमासमनन्तशक्तेः रूपं विचित्रमिदमस्य विवृणवतो मे मारीरिशिष्टनिगमस्य गिरां विसर्गः सोऽसावदभ्रकरुडो भगवान् विवृद्धः प्रेमस्मितेन नयनाम्बुरुहं विजृम्भन्त्थाय विश्वविजयाय च नो विषादं माधव्या गिरापने तात्पुरुषः पुराणः मैत्रेय उवाच स्वसम्भवं निशाम्यैवं तपो विद्यासमाधिभिः यावन्मनोवचस्तत्त्वा विररामसखिन्नवद् अथाभिप्रेतमन्वीक्ष्य ब्रह्मणो मधुसूदनः विषण्णचेतसं तेन कल्पव्यतिकराम्बसालोकसंस्थानविज्ञान आत्मनः परिहिद्यतः तमाहागाधया वाचा कश्मलं शमयन्निव श्रीभगवानवाच मा वेदगर्भगास्तन्द्रीं सर्गोद्यममावह तन्मया पादितं ह्यग्रम्यन्मां प्रार्थयते भवान् भूयस्त्वं तप आतिष्ठ विद्यां चैव मदाश्रयाम् ताभ्यामन्तर्हृदि ब्रह्मन् लोकान् द्रक्ष्यस्य पावृतान् तत आत्मनिलोके च भक्तियुक्तः समायतः दृष्टासि मां ततं ब्रह्मन्मयि लोकांस्त्वमात्मनो यदा तु सर्वभूतेषु दारुष्वग्निमिव स्थितं प्रतिचक्षीत मां लोको जहियात्तर्येव कश्मलं यदा रहितमात्मानं भूतेन्द्रियगुणाशयैः स्वरूपेण मयोपेतं पश्यन् स्वराज्यमृच्छति नानाकर्मवितानेन प्रजा बहुवीः सिसृक्षतः नात्मावसीदत्यस्मिंस्ते वर्षीयान् मदनुग्रहः ऋषिमाद्यन्न बध्नाति पापीयान्स्त्वां रजो गुणः यन्मनो मयि निर्बद्धं प्रजाः संसृजतोऽपि ते ज्ञातोऽहं भवतात्पद्यो दुर्विज्ञयोऽपि देहिनां यन्मां त्वं मन्यसे युक्तं भूतेन्द्रियगुणात्मभिः तुभ्यं मद्विचिकित्सायामात्मा मे दर्शितो बहिः नालेन सलले मूलं पुष्करस्य विजन्मतः यच्चकरथाङ्गमत्स्तोत्रं मत्कथाभ्युदयाङ्कितं यद्वा तपसि ते निष्ठा स एष मदनुग्रहः प्रीतोऽहमस्तु भद्रन्ते लोकानां विजयेच्छया यतस्तौषीर्गुणमयं निर्गुणं मानवर्णयन् एतेन पुमान् नित्यं स्तुत्वा स्तोत्रेण मां भजेत् तस्याशु सम्प्रसीदयं सर्वकामवरेश्वरः पूर्तेन तपसा यज्ञैर्दानैर्योगसमाधिना राद्धं निःश्रेयसं पुंसां मत्प्रीतिस्तत्त्वविन्मतम् अहमात्मात्मनां धातः प्रेष्ठः सन् प्रेयसामपि अतो मयिरितिं कुर्याद्देहादिर्यत्कृते प्रियः सर्ववेदमयेनेदमात्मनात्मात्मयोनिना प्रजाः सृज यथा पूर्वं याश्च मय्यनुशीरते मैत्रेय उवाच तस्मा एवं जगत्स्रष्टरे प्रधानपुरुषेश्वरः व्यज्येदं स्वेन रूपेण कञ्जनाभस्तिरोदधे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे नवमोऽध्यायः कृष्णाय वासुदेवाय
हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो अथ नमः। दशमोऽध्यायः। विदुरोवाच अन्तर्हिते भगवते ब्रह्मालोकपितामहः प्रजाः ससर्जकदता देहिकीर्मानसीर्विभूये च मे भगवन् पृष्टास्त्वय्यर्था बहुवित्तमः तानवतस्वानुपूर्व्येन चिन्तनः सर्वसंशयान्। सूत उवाच एवं सञ्चोदितस्ते नक्षत्रा कौशारवो मनी प्रीतप्रत्याह तान् प्रश्नान् हृदयस्थानत भार्गव। मैत्रेय उवाच विरिञ्चोऽपि तथा चक्रे दिव्यं वर्षशतं तप आत्मन्यात्मानमाविश्येदाः भगवानज तद्विलोक्याब्जसम्भूतो वायुना यदधिष्ठितः पद्ममम्भश्च तत्कालकृतवीर्येण कम्पितं तपसा येदमानेन विद्यया चात्मसमस्तया बिवृद्धिविज्ञानबलोन्यपादवायों सहाम्बसा तद्विलोक्य यद्व्यापि पुष्करं यदधिष्ठितम् अनेन लोकान् प्राग्लीनान् कल्पितास्मीत्य चिन्तयत् पद्मकोशं तदाविश्य भगवत्कर्मचोदितः एकं व्यभाङ्क्षे दुर्धा त्रिधा भाव्यं द्विसप्तधा एतावाञ्जीवलोकस्य संस्थाभिदस्समाहृतः धर्मस्य हि निमित्तस्य विपाकः परमेष्ठ्यसौ। विद्रोवाच यदाथ बहुरूपस्य हरिरद्भुतकर्मणो कालक्ष्यं लक्षणं ब्रह्मन् यथा वर्णयनः प्रभो। मैत्रेय उवाच गुणव्यतिकराकारो निर्विशेषो प्रतिष्ठितः पुरुषस्तदपादानमात्मानं लीलयास्त्रयत् विश्वं वै ब्रह्मतन्मात्रं संस्थितं विष्णुमाया ईश्वरेण परिच्छिन्नं कालेन व्यक्तिमूर्धना यथेदानीं तथाग्रे च पश्चादप्येतदीदृशं सर्गो न विविधस्तस्य प्राकृतो वैकृतस्य कालद्रव्यगुणिरस्य त्रिविधः प्रतिसङ्क्रमः आद्यस्तमहतः सर्गो गुणवैषम्यमात्मनः द्वितीयस्तहमो यत्र द्रव्यज्ञानक्रियोदयो भूतसर्गस्तृतीयस्तु तन्मात्रो द्रव्यशक्तिमान् चतुर्थः इन्द्रियस्सर्गो यस्तु ज्ञानक्रियात्मको विकारको देवसर्गः पंचमो यन्मयं मनः षष्ठस्तु तमसः सर्गो यस्तु बुद्धिकृतः प्रभो। षड्मे प्राकृतः सर्गा वैकृतानपि मे शृणु रजो भाजो भगवतो लीलयं हरिमेधसः। सप्तमो मुख्यसर्गस्तु षड्विधस्तस्त्वशाञ्चयः वनस्पत्योषधिलता त्वक्सारा विरुधो द्रुमः उत्स्रोतसस्तमः प्रायान्तःस्पर्शाविशेषणः तिरश्चामष्टमः सर्गस्सोऽष्टाविंशद्विधो मतः अविधो भूरितमसो घ्राणज्ञा हृद्यवेदिनः गौरजो महेशः कृष्णः सूकरो गवयोरुरुः द्विषफाः पशवश्चेमे अविरुष्ट्रश्च सत्तमः खरोश्वोष्वतरो गौरः शरभश्च मरी तथा एते चैकशफाः क्षत्तः शृणु पञ्चनखान् पशून् श्वासृगालो वृको व्याघ्रो मार्जारः श्वासृगालो वृको व्याघ्रो मार्जारः शशिशल्लको सिंहः कपिर्गजः कूर्मो गोधा च मकरादयो कङ्कगृद्धः वटश्येन भासभल्लूकपर्यणः हंससारसचक्राहव काकोलूकादयः खगाः अर्वाक् स्रोतस्त्व नवमः क्षत्तरेकविधो नृणां रजोधिकाः कर्मपरा दुःखे च सुखमानिनः वैकृतास्त्रय एवैते देवसर्गश्च सप्तमो वैकारिकस्तु यः प्रोक्तः कौमारस्तु भयात्मको देवसर्गश्चाष्टविधो विबुधाः पितरो सुराः गन्धर्वाप्सरसः यक्षरक्षांसि चारणाः भूतप्रेतपिशाचाश्च विद्याध्राः किन्नरादयः दशैते विदुराख्याताः सर्गास्ते विश्वसकृताः। अतः परं प्रवक्ष्यामि वंशान् मन्वन्तरान् च एवं रजः प्लुतः स्रष्टा कल्पादिष्वात्मभूर्हरिः सृजत्यमोघसङ्कल्प आत्मैवात्मानमात्मना। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे दशमोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। अथैकादशोऽध्यायः। मैत्रेय उवाच चरमसद्विशेषाणामनेको संयुतः सदा परमाणुस्य विज्ञेव निर्णामैक्यभ्रमो यतः सत एव पदार्थस्य स्वरूपावस्थितस्य यत् कैवल्यं परममहानविशेषो निरन्तर एवं कालोऽप्यनुमितः सौक्ष्म्ये स्थौल्ये च सत्तमः संस्थानभक्त्या भगवान् व्यक्तो व्यक्तभुग्विभुः सकालः परमाणुर्वीयो भुङ्क्ते परमाणुतान् सतो विशेषभुग्यस्तु सकालः परमो महान् अणुर्द्वौ परमाणु स्यात् त्रसरेणुस्त्रयः स्मृतः जालार्करश्म्यवगतः खमैवानुपतन्नगात् त्रसरेणुत्रिकं भुङ्क्ते यक्कालस्मृतः शतभागस्तु वेधः स्यात् तैस्त्रिभिस्तु लवः स्मृतः निमेषस्त्रिलवो ज्ञेय आम्नातस्ते त्रयः क्षणः क्षणान् पञ्चविदो काष्ठां लघुता दशपञ्च च लघूनि वै समाम्नाता दशपञ्च च नाडिका ते द्वे मुहूर्तः प्रहरः षड्यामः सप्तवान्द्रिणां द्वादशार्धफलोन्मानं चतुर्भिश्चतुरङ्गुलैः स्वर्णमाशैः कृतच्छिद्रं यावत् प्रस्थजलप्लुतं यामाश्चत्वारश्चत्वारो मर्त्यानामहनि उभे पक्षः पञ्चदशाहान् शुक्लः कृष्णश्च मानद तयोः समुच्चयो मासः पितॄणां तदहर्निशं द्वौ तावृतुश्षडयनं दक्षिणं चोत्तरं दिवि अयने चाहनि प्राहुर्वत्सरो द्वादशः स्मृतः
अजने चाहनि प्राहुर्वत्सरो द्वादश स्मृतः संवत्सरशतं नृणां परमायुर्निरूपितं ग्रहर्क्षताराचक्रस्थः परमाण्वादिना जगत्संवत्सरावसानेन पर्येत्य निमिषो विभु संवत्सरः परिवत्सर इडावत्सर एव च नवत्सरो वत्सरस्य विदुरीवं प्रभाष्यते यः सृज्य शक्तिमुरुधोच्छ्वसयन् स्वशक्त्या पुंसो भ्रमाय दिवि धावति भूतभेदः कालाख्यया गुणमयं क्रतुभिर्वितन्वंस्तस्मै बलिं हरत वत्सरपञ्चकाय विदुर उवाच पितृदेव मनुष्याणामायुः परिमितं स्मृतं परेषां गतिमाचक्षो ये स्युः कल्पाद्बहिर्वितः भगवान् वेदकालस्य गतिं भगवतो ननु विश्वं विचक्षते धीरा योगराध्येन चक्षुषा मैत्रेय उवाच कृतं त्रेता द्वापरञ्च कलिश्चेति चतुर्युगं दिव्यैर्द्वादशभिर्वर्षैः सावधानं निरूपितं चत्वारित्रेण द्विचैकं कृतादिषु यथाक्रमं सङ्ख्यातानि सहस्राणि द्विगुणानि शतानि च सन्ध्यांशयोरन्तरेण यक्कालः शतसङ्ख्ययोः तमेवाहुर्युगं तज्ज्ञा यत्र धर्मो विधीयते धर्मश्चतुष्पान् मनुजान् कृते समनुवर्तते स एवान्येष्वधर्मेण व्यतिपादेन वर्धता त्रैलोक्यायुगसहस्रं बहिरा ब्रह्मणोदनं तावत्येव निशातात यन्निमीलते विश्वसर्ग निशावसान आरब्धो लोककल्पो न वर्तते यावद्दिनं भगवतो मनून् भुञ्जश्चतुर्दशो स्वं स्वं कालं मनुर्भुङ्क्ते साधिकां ह्येकसप्ततिं मन्वन्तरेषु मनवस्तत्वं शार्षयस्वराः भवन्त चैव जुगपत्सुरेशाश्चानुये च तान् एष दैनन्दिनः सर्गो ब्राह्मस्त्रैलोक्यवर्तनो त्रियं निरिपित्रदेवानां सम्भवो यत्र कर्मभिः मन्वन्तरेषु भगवान् बिभ्रत्सत्वं स्वमूर्तिभिः मन्वादिभिरिदं विश्वमवत्युदितपौरुषः तमो मात्रामुपादाय प्रतिसंरुद्धविक्रमः कालेनानुगता शेष आस्ते तूष्णीं दिनात्यजे तमेवान्वपिधीयन्ते लोकाभूरादयस्त्रियः निशायामनवृत्तायां निर्मुक्तशशिभास्करम् त्रैलोक्यां दह्यमानायां शक्त्या सङ्कर्षणाग्ननायान्त्युष्मणामहरलोका जनं भृगवादयोर्दिताः तावत् त्रिभुवनं सद्यः कल्पान्ते धीतसिन्धवः प्लावयन्त्युत्कटाटोपचण्डवातेरितोर्मजः अन्तस्सु तस्मिन् सललोवास्तेनन्तासनो हरियोगनिद्रानमीलाक्षस्तूयमानो जनालयैः एवं विधिरहोरात्रैः कालगत्योपलक्ष्यते हि अपक्षतमिवास्यापि परमायुर्वयशतं यदर्धमायुषस्तस्य परार्धमभिधीयते पूर्वः परार्धोपक्रान्तो ह्यप्रोद्य प्रवर्तते पूर्वस्यादौ परार्धस्य ब्राह्मो नाम महानभूत् कल्पो यत्राभवद्ब्रह्मा शब्दब्रह्मेति यं विदुः तश्चैव चान्ते कल्पो भूदियं पाद्मम् अभिचक्षते यद्धरेर्नाभिसरसो आसील्लोकसरोरुहम् अयं तु कथितः कल्पो द्वितीयस्यापि भारतो वाराह इति विख्यातो यत्रासीत् सूकरो हरिः कालोऽयं द्विपरार्धाख्यो निमेषे उपचर्यते अव्याकृतस्यानन्तस्य अनादिर्जगदात्मनः कालोऽयं परमाण्वादिर्द्विपरार्धान्त ईश्वरः नैवेशितं प्रभुर्भुम्न ईश्वरो धाम मानिनां विकारैः सहितो युक्तैर्विशेषाद्विरावृतः अण्डकोशो बहिर्यं 50 कोटिविस्तृतः दशोत्तराधिकैर्यत्र प्रविष्टः परमाणुवत् लक्ष्यतेऽन्तर्गताश्चान्ये कोटिशो ह्यण्डराशयः तदाहुरक्षरं ब्रह्म सर्वकारणकारणं विष्णोर्धाम परं साक्षात् पुरुषस्य महात्मनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे एकादशोऽध्यायः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। अथ द्वादशोऽध्यायः मैत्रेयो उवाच इति ते वर्णितक्षत्तः कालाख्यः परमात्मनः महिमा वेदगर्भोऽथ यथा साक्षीन्नबोधमे ससृजाग्रेन्धतामिश्रमधतामिश्रमादिकृत् महामोहञ्च मोहञ्च तमश्चाज्ञानवृत्तयः दृष्ट्वा वापीयसीं सृष्टिं नात्मानं बभुमन्यत भगवद्ध्यानपूतेन मनसान्यां ततो सृजत् सनकञ्च सनन्दञ्च सनातनमथात्मभूः सनत्कुमारञ्च मुनीन् निष्क्रियान् ऊर्ध्वरेतसः तान् बभाषे स्वभूः पुत्रान् प्रजाः सृजत पुत्रकाः तन्नेच्छन्मोक्षधर्माणो वासुदेवपरायणः सोऽवध्यातस्वतैरेवं प्रत्याख्यातानुशासनैः क्रोधं दुर्विषहं जातं नियन्तुमुपचक्रमे धियान् गृह्यमाणोऽपि भ्रुवोर्मध्यात् प्रजापतेः सद्यो जायत तन्मन्युः कुमारो नीललोहितः स वैरुरोध देवानां पूर्वजो भगवान् भवः नामानि कुर्मे धातस्थानानि च जगद्गुरो इति तस्य वचः पाद्मो भगवान् परिपालयन् अभ्यधात् भद्रया वाचा मारोदीस्तत्करोमि ते यदरोदिः सुरश्रेष्ठः सोद्वेग इव बालकः ततस्त्वामभिधास्यन्ति नाम्ना रुद्र इति प्रजाः हृदिन्द्रियाण्यसुरव्योम वायुरग्निर्जलं मही सूर्यश्चन्द्रस्तपश्चैव स्थानान्यग्रे कृतानि मे मन्युर्मनुर्महिनसो
महाञ्च विरतध्वजः जग्ररीता भवः कालो वामदेवो धृतव्रतः धीरवृत्तिरुशनो मा च नियुत्सर्पिरिलाम्बिका इरावती सुधादीक्षा रुद्राण्योरुद्धृते स्त्रियः गृहाणीतानि नामानि स्थानानि च सयोषण एविसृज प्रजावभिः प्रजानामसि यत्पतिः इत्यादिष्टस्य गुरुणा भगवान् नीललोहितः सत्त्वाकृतस्वभावेन ससृजात्मो समाः प्रजाः रुद्राणां रुद्रसृष्टानां समन्ताद्ग्रसतां जगत्नशाम्यासङ्ख्यशो यूथान् प्रजापतिरशङ्कत अलं प्रजाभिस्सृष्टाभिरीदृशीभिः सुरोत्तमो मया सह दहन्तीभिर्दिशश्चक्षुभिरुल्बणैः तपातिष्ठभद्रन्ते सर्वभूतसुखावहं तपसि वेथा पूर्वं सृष्टा विश्वमिदं भवान् तपसैव परं ज्योतिर्भगवन्तम् अधोक्षजं सर्वभूतगुहावासमञ्जसा विन्दते पुमान् मैत्रेय उवाच एवमात्मभवादिष्टः परिक्रम्य गिरां पतिं पाठमित्यमुमामन्त्र्य विवेश तपसेवनम् अथाभिध्यायतः सर्गं दशपुत्राः प्रजगिरे भगवच्छक्तियुक्तस्य लोकसन्तानहेतवः मरीचिरत्र्यङ्गिरसौ पुलस्त्यः पुलः क्रतु भृगुर्वसिष्ठो दक्षस्य दशमस्तत्र नारदः उत्सङ्गान्नारदो यज्ञे दक्षोऽङ्गुष्ठात् स्वयंभवो प्राणाद् वसिष्ठः सञ्जातो भृगुस्त्वचिकरात् कृतु पुलहो नावितो यज्ञे पुलस्त्यः करणयोर्ऋषिः अङ्गिरामुखतो क्षणोत्रिर्मरीचिर्मनसो भवत् धर्मस्तनात् दक्षिणतो यत्र नारायण स्वयं अधर्मः पृष्ठतो यस्मान् मृत्युर्लोकभयङ्करः हृदि कामो भवः क्रोधो लोभश्चाधरदच्छदात् आस्यादवाक्सिन्धवो मेढ्राण्डर्रितिः पायोरघाश्रयः छायायाः कर्तुमो यज्ञे देवहूत्याः पतिः प्रभुः मनसो दोह्यतश्चेदं यज्ञे विश्वकृतो जगत् वाचं दोहितरं तन्वीं स्वयंभूर्हरतीं मनः अकामां चकमेक्षत्तः सकाम इति न श्रुतं तमधर्मे कृतमतिं विलोक्य पितरं सुताः मरीचमुख्यामर्यो विश्रम्भात् प्रत्यपोधयन्नैतत्पूर्वैः कृतं त्वद्येन करिष्यन्ति चापरे यत्त्वं दुहितरं गच्छेरनिगृह्याङ्गजं प्रभु तेजीयसामपि हेतन्न शुश्लोक्यं जगद्गुरो यद्वृत्तमनुतिष्ठन् वै लोकक्षेमाय कल्पते तस्मै नमो भगवते एतं स्वेन रोचषा आत्मस्थं व्यञ्जयामास सतर्वं पातुमर्हति स इत्थं गृणतः पुत्रान् पुरो दृष्ट्वा प्रजापतीन् प्रजापतिपतिस्तन्वं तत्याजव्रीडितस्तदा तां दिशो जगृहुर्घोरां निहारं यद्विदुस्तमः कदाचित् ध्यायतः स्रष्टुर्वेद आसंश्चतुर्मुखात् कथं स्रक्ष्याम्यहं लोकान् समवेतान् यथा पुरा चातुर्होत्रं कर्मतन्त्रम् उपवेदनयैः सह धर्मस्य पादाश्चत्वारस्तथैवाश्रमवृत्तयः विदुर उवाच सवै विश्वसृजामीशो वेदादीन्मुखतोऽसृजत् यद्यद्येनासृजद्देवस्तन्मे ब्रूहि तपोधना मैत्रेय उवाच ऋग्यजुस्सामाथर्वाख्यान् वेदान् पूर्वादिभिर्मुखैः शस्त्रमिज्यां स्तुतिस्तुवं प्रायश्चित्तं विधात् क्रमात् आयुर्वेदं धनुर्वेदं गान्धर्वं वेदमात्मनः स्थापत्यं चासृजद्वेदं क्रमात् पूर्वादिभिर्मुखैः इतिहासपुराणानि पञ्चमं वेदमीश्वरो सर्वेभ्येव वक्तृभ्यः ससृजे सर्वदर्शनो षोडशयुक्तौ पूर्ववक्त्रात् पुरीष्यग्निष्टुतावथ आप्तोर्यामातिरात्रौ च वाजपेयं सगोसवं विद्यादानं तपस्सत्यं धर्मस्येति पदानि च आश्रमांश्च यथासङ्ख्यम् असृजत् सहवृत्तिभिः सावित्रं प्राजापत्यं च ब्राह्मं चाथ बृहत्तथा वार्तासञ्चयशालीनशिलोञ्च इति वैगृह्य वैखानसा बालखिल्योदुम्बरः फेनपावरे न्यासे कुटीचकः पूर्वं बभूवो हंसनिष्क्रियौ आन्वीक्षिकी त्रयी वार्ता दण्डनीतिस्तथैव च एवं व्याहृतयश्चासन प्रणवो हि यस्य दर्हतः तस्योष्णगासील्लोमभ्यो गायत्री च त्वचो विभो त्रिष्टुं मांसात् स्नुतोऽनुष्टुप्जगत्यत्स्थनः प्रजापतेः मज्जायाः पङ्क्तिरुत्पन्ना बृहती प्राणतो भवत् स्पर्शस्तस्या भवज्जीवस्वरो देह उदाहरत ऊष्माणमिन्द्रियाण्याहुरन्तस्थाबलमात्मनः स्वराः सप्तविहारेण भवन्ति स्म प्रजापतेः शब्दब्रह्मात्मनस्तस्य व्यक्तात्मनः परः ब्रह्मावभाति विततो नानाशक्त्युपबृंहितः ततो परामुपादाय ससर्गाय मनो दधे ऋषीणां भूरिवीर्याणामपि सर्गमविस्तृतं ज्ञात्वा तद्धृतिये भूयश्चिन्तयामास कौरव अहो अद्भुतमेतन्मे व्यापृतस्यापि नित्यता न ह्येधन्ते प्रजानूनं दैवमत्र विघातकम् एवं युक्तकृतस्तस्य दैवं चावीक्षतस्तदा कस्य रूपमभूद्वेधायत्कायमभिचक्षते ताभ्यां रूपविभागाभ्यां मिथुनं समपद्यत यस्तु तत्र पुमांसो भून्मनुस्वयंभुवस्वराट् स्त्रियासीच्छतरूपाख्या महेशस्य महात्मनः तदा मिथुनधर्मेण प्रजा ह्येधां बभूविरे स चापि शतरूपायां पञ्चापत्यान्यजीजनत् प्रियव्रतोत्तानपादौ तिस्रः कन्याश्च भारतो आकूतिर्देवहूतिश्च प्रसूतिरिति सत्तमो आकूतिं रुचये प्रादात् कर्दमायतु मध्यमां दक्षायादात् प्रसूतिं च यत आपूरितं जगत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे द्वादशोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो
अथ त्रयोदशोऽध्यायः श्रीशुकोवाच न शम्यवाचं वदतो मुनिः पुण्यतमां नृप भूय पप्रच्छ कौरव्यो वासुदेवकथाद्रितः विदुर उवाच स वै स्वयंभुवः सम्राट् प्रियः पुत्रस्वयंभुवः प्रतिलभ्य प्रियां पत्नीं किं चकार ततो मुने चरितं तस्य राजर्षेरादिराजस्य सत्तमो ब्रूहि मे श्रद्दधानाय विश्वक्सेनाश्रयो हि असौ श्रुतस्य पुंसां सुचिरश्रमस्य नन्मुञ्जसा सूरिभिरीडितो रथः यत्तद्गुणानश्रवणं मुकुन्दपादारविन्दं हृदयेषु येषां श्रीशुकोवाच इति ब्रवाणं विदुरं विनीतं सहस्रशीर्ष्णश्चरणोपधानं प्रहृष्टरोमा भगवत्कथायां प्रणीयमानो मुनिरभ्यचष्ट मैत्रेय उवाच यदा स्वभार्यया साकं जातस्वयंभुवमनुः प्राञ्जलिप्रणतश्चेदं वेदगर्भमभाषत त्वमेकस्सर्वभूतानां जन्मकृद्वृत्तितः पिता अथापि नः प्रजानान्ते शुश्रूषाकेन वा भवेत् तद्विधेहि नमस्तभ्यं कर्मस्वीड्यात्मशक्तिषु यत्कृत्वेहेषु विश्वक् अमुत्र च भवेद्गतिः ब्रह्मोवाच प्रीतस्तुभ्यमहं तात स्वस्तिस्ताद्वां क्षितीश्वरो यन्निर्व्यलीकेन हृदाशाधिमेत्यात्मनार्पितम् एतावत्यात्मजैर्वीरकार्याय विचित्रगुरौ शक्त्या प्रमत्तैर्गृह्येत सादरं गतमत्सरिः सत्त्वमस्यामपत्यानि सदृशान्यात्मनो गढैः उत्पाद्य शासधर्मेण गां यज्ञैः पुरुषं यज परं शुश्रूषणं मह्यं स्यात् प्रजारक्षया नृप भगवांस्ते प्रजाभृतर्षिकेशो न तुष्यति येषां न तुष्टो भगवान् यज्ञलिङ्गो जनार्दनः तेषां श्रमो ह्यपार्थः यदात्मानाद्रतस्वयं मनोरवाच आदेशेऽहं भगवतो व्रतेयामि वसूदनास्थानं तिहानुजानीहि प्रजानां मम च प्रभो यदोकस्सर्वसत्त्वानां मही मग्नामहं अस्या उद्धरणे यत्नो देवदेव्यावधीयतां मैत्रेयवाच परमेष्ठीत्पां मध्ये तथा सन्नामपेक्ष्य गां कथमेनां समन्वेष्येति दध्यौ धियाचरं सृजतो मेक्षितर्वारभिः प्लाव्यमाना रसां गता अथात्र किमनुष्ठेयमस्माभिः सर्गयोजितैः यस्याहं हृदयादासं स ईशो विदधातु मेत्यभिध्यायतो नासा विवरात् सहसा नघो वराहतो को निरगात् अङ्गुष्ठपरिमाणकः तस्याभिपश्यतः खस्थः क्षणेन किल भारत गजमात्रः पववृधे तदद्भुतमभून्महद्मरीचि प्रमुखैर्विप्रैः कुमारैर्मनुना सह दृष्ट्वा तत्सौकरं रूपं तर्कयामास चित्रधा किमेतत्सौकरव्याजं सत्त्वं दिव्यमवस्थितम् अहो बताश्चर्यमिदं नासायामे विनिश्रितं दृष्टोऽङ्गुष्ठशिरो मात्रः क्षणात् गण्डशिलासमः अपि स्विद्भगवानेशो यज्ञो मे खेदयन्मनः इति मीमांसतस्तस्य ब्रह्मणः सह सूनभिः भगवान् यज्ञपुरुषो जगर्जागीन्द्रसन्निभो ब्रह्माणं हर्षयामास हरिस्तांश्च तुजोत्तमान् स्वगर्जितेन ककुभः प्रतिस्वनयता विभुः निशम्यते घर्घरितं स्वखेदक्षैष्णमायामये सूकरस्य जनस्तपस्सत्यनिवासिनस्ते त्रिभिः पवित्रैर्मुनयो गृह्णन् स्म तेषां सतां वेदवितानमूर्तिर्ब्रह्मावधारयात्मगुणानुवादं विनद्य भूजो विबुधोदयाय गजेन्द्रलीलो जलमाविवेशो उत्क्षिप्तपालः खचरकठोरो सटाविधर्मन् खररोमशत्वक् खुराहताभ्रः सितदंष्ट्रीक्षा ज्योतिर्बभासे भगवान् महीद्र घ्राणेन पृथिव्याः पदवीं विजिघ्रन् क्रोडापदेशस्वयमध्वराङ्गः करालदंष्ट्रोऽप्यकरालदृगभ्यामद्वीक्ष्य विप्राणि गृणतो विशत्कं स वज्रकूटाङ्गनपातवेगो विशीर्णकुक्षीस्तनयन्नदन्वान् उत्सृष्टदीर्घोर्मभुजैरिवारतश्चक्रुषे यज्ञेश्वर पाहि मेति खुरैः क्षुरप्रैर्दर्यंस्तदापवोत्पारपारं त्रिपरूरसायां ददर्शगां तत्र स्वशुभसुरग्रे यां जीवधानीं स्वयमभ्यदत्त स्वदंष्ट्रयोद्धृत्य महीं निमग्नां सौत्थित समरुरुचेरसायाः तत्रापि दैत्यं गदया वदन्तं सुनावसन्दीपिततीव्रमन्युः जघानरुन्धानमसह्य विक्रमं सलीलयेभं मृगराडिवाम्भसि तद्रक्तपङ्काङ्कितगण्डतुण्डो यथा गजेन्द्रो जगतीं बिभिन्दन् तमालनीलं सितदन्तकोट्याक्षमामत्क्ष्यबन्तं गजलीलयाङ्ग प्रज्ञायबद्धाञ्जलयो नवाकैर्विरिञ्चि मुख्या उपतस्थुरीशं ऋषयौचु जितं जितं ते जितयज्ञभावन त्रयीं तनुं स्वां परिधुन्वते नमः यद्रोमगर्तेषु निलिल्युरध्वरास्तस्मै नमः कारणसूकरायते रूपं तवैतन्ननु दुष्कृतात्मनां दुर्दर्शनं देव यदध्वरात्मकं छन्दांसि यस्य त्वचि बर्हिरोमस्वाज्यं दृशित्वं घ्रिषु चातुर्होत्रं सृक्तुण्ड आसीत् स्रुव ईशनासयोः इडोदरेश्चमसाः कर्णरन्ध्रे प्राशित्रमास्ये ग्रसने ग्रहास्तु ते यच्चर्वणन्ते भगवन्नग्निहोत्रं दीक्षानुजन्मोपसदशिरोधरं त्वं प्रायणीयोदयनीयदंष्ट्रः जिह्वा प्रवर्ग्यस्तव शीर्षकं क्रतोः सभ्यावसथ्यं चितयोऽसवोहिते सोमस्तु रेतः सवनान्यवस्थितिः संस्था विभेदास्तव देवधातवः सत्राणि सर्वाणि शरीरसन्निभृतानि
सन्धिस्त्वं सर्वयज्ञक्रतुरिष्टिबन्धनः नमो नमस्तेऽखिलमन्त्रदेवता द्रव्याय सर्वक्रतवे क्रियात्मने वैराग्यभक्त्यात्मजयानुभावितज्ञानाय विद्यागुरवे नमो नमः द्रंष्ट्राग्रकोट्या भगवंस्त्वया धृता विराजते भूधर भूसभूधरा यथा वनान्निस्सरतो दता धृता मतङ्गजेन्द्रस्य सपत्रपद्मिनी त्रयीमयं रूपमिदं च सौकरं भूमण्डले नाथ दताधृतेन ते चकास्ति शृङ्गोढघनेन भूयसा कुलाचलेन्द्रस्य यथैव विभ्रमः संस्थापयैनां जगतां सतस्थुषां लोकाय पत्नीमसि मातरं पिता विधेम चास्यै नमसा सह त्वया यस्यां स्वतेजोऽग्निमिवारणावधाः कश्रद्दधीतान्यतमस्तव प्रभो रसां गताया भुव उद्विवर्हणं न विस्मयोऽसौ त्वयि विश्वविस्मये यो माययेदं ससृजेति विस्मयं विधुन्वता वेदमयं निजं वपुर्जनस्तपः सत्यनिवासिनो वयं सटाशिखोद्धूतशिवाम्बुबिन्दुभिर्विमृज्यमाना भृशमीशपाविताः स वै बतभ्रष्टमतिस्तवैषते यः कर्मणां पारमपारकर्मणः यद्योगमाया गुणयोगमोहितं विश्वं समस्तं भगवन् विधेहिषं मैत्रेय उवाच इत्युपस्थीयमानस्तैर्मुनिभिर्ब्रह्मवादिभिः सलिले स्वखुराक्रान्ते उपाधत्तावितावनिं स इत्थं भगवानुर्वीं विश्वक्सेनः प्रजापतिः रसाया लीलयोन्नीताम् अप्सुन्यस्य ययौ हरिः य एवमेतां हरिमेधसो हरेः कथां सुभद्रां कथनीयमायिनः शृण्वीत भक्त्या श्रवयेत वोषतीं जनार्दनोऽस्याशु हृदि प्रसीदति तस्मिन् प्रसन्ने सकलाशिषां प्रभौ किं दुर्लभं ताभिरलं लवात्मभिः अनन्यदृष्ट्या भजतां गुहाशयः स्वयं विधत्ते स्वगतिं परः परां को नाम लोके पुरुषार्थसारवित् पुरा कथानां भगवत्कथासुधाम् आपीय कर्णाञ्जलिभिर्भवापहाम् अहो विरज्येत विना नरेतरम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे वराहप्रादुर्भावानुवर्णने त्रयोदशोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। अथ चतुर्दशोऽध्यायः। श्रीशुक उवाच निशम्य कौशारविणोपवर्णिताम् हरेः कथां कारणसूकरात्मनः पुनः स पप्रच्छ तमुद्यताञ्जलिर्न चातितृप्तो विदुरो धृतव्रतः। विदुर उवाच
तेनैव तु मुनिश्रेष्ठ हरिणा यज्ञमूर्तिना आदिदैत्यो हिरण्याक्षो हत इत्यनुशश्रमो तस्य चोद्धरतः क्षोणीं स्वदंष्ट्राग्रेण लीलया दैत्यराजस्य च ब्रह्मन् कस्माद्धेतोरभून्मृधः मैत्रेय उवाच साधुवीरत्वया पृष्टमवतारकथां हरेः यत्त्वं पृच्छसि मर्त्यानां मृत्युपाशविशातनीं यजोत्तानपदः पुत्रो मुनिना गीतयार्भकः मृत्योः कृत्वैव मूर्धन्यङ्घ्रिमारुरोह हरेः पदमथात्रापीतिहासोऽयं श्रुतो मे वर्णितः पुरा ब्रह्मणा देवदेवेन देवानामनुपृच्छतां दितिर्दाक्षायणी क्षत्तरमारीचं कश्यपं पतिम् अपत्यकामा च कवे सन्ध्यायां हृच्छयार्दिता इष्ट्वाग्निजौहं पयसा पुरुषं यजुषां पतिं निम्लोचत्यर्क आसीनम् अग्न्यगारे समाहितं दितिरुवाच एष मां त्वत्कृते विद्वन् काम आत्तशरासनः दुनोति दीनां विक्रम्य रम्भामिव मतङ्गजः तद्भवान् दह्यमानायां सपत्नीनां समृद्धिभिः प्रजापतीनां भद्रन्ते मय्या युङ्क्तावनुग्रहं भर्तर्याप्तोर्मानानां लोकानां विशते यशः पतिर्भवद्विधो यासां प्रजयाननुजायते पुरापितानो भगवान् दक्षो दुहितृवत्सलः कं वृणीतवरं वत्सायत्यपृच्छतनः पृथक् स विदित्वात्मजानान्नो भावं सन्तानभावना त्रयोदशा ददात् तासां यास्ते शीलमनुव्रताः अथ मे कुरु कल्याणकामं कञ्जविलोचनम् आरतोपसर्पणं भूमन्नमोघं हीमहीयसी इति तां वीरमारीच कृपणां बहुभाषिणीं प्रत्याहानुनयन् वाचा प्रवृद्धानङ्गकश्मलामेष तेऽहं विधास्यामि प्रियं भीर्यदिच्छसि तस्या कामं न कः कुर्यात् सिद्धिस्त्रैवर्गिकीयतो सर्वाश्रमानुपादाय साश्रमेण कलत्रवान् व्यसनारळवमत्येति जलयानिर्यथारळवं व्यामाहुरात्मनो हेरधं श्रेयस्कामस्य मानिनी यस्यां स्वधुर्मध्यस्य पुमांश्चरति विज्वरः यामाश्चत्येन्द्रियारातीन्दुर्या नितराश्रमैः वयं जयेमहेलाभिर्दस्योन्दुर्गपतिर्यथा न वयं प्रभवस्तां त्वामनुकर्तुं गृहेश्वरी अप्यायुषा वा कार्त्स्न्येन ये चान्ये गुणगृध्नवः अथापि काममेतन्ते प्रजात्यै करवाण्ड्यलं यथा मां नातिवोचन्ति मुहूर्तं प्रतिपालय एषा घोरतमा वेला घोराणां घोरदर्शना चरन्ति अस्यां भूतानि भूतेशानुचराणि च एतस्यां साध्विसन्ध्यायां भगवान् भूतभावना परीतो भूतपरिषद्भ्रभृषेणाटति भूतराट्श्मशानचक्राण्डलधूलिधूम्र विकीर्णविद्युतजटाकलापः भस्मावकुण्ठामलरुक्मदेहो देवस्त्रिभिः पश्यति देवरस्तेन यस्य लोके स्वजनः परो वा नात्यादृतो नोत कश्चिद् विगर्ह्यः वयं व्रतैर्यच्चरणापविद्धामाशा स्महे जाम्बतभुक्तभोगां यस्यानवद्याचरितं मनीषलो गृह्णन्त्यविद्यापटलं बिभित्सवो निरस्तसाम्यातिशयोऽपि यत् स्वयं पिशाचचर्यामचरद्गतिः सतां हसन्ति यस्याचरितं हि दुर्भगाः स्वात्मन् ऋतस्याविदुषः समीहितं यैर्वस्त्रमाल्याभरणानुलेपनैः स्वभोजनं स्वात्मतयोपलालितं ब्रह्मादयो यत्कृतसेतुपाला यत्कारणं विश्वमिदं च माया आज्ञाकरी तस्य पिशाचचर्या अहो विभुम्नश्चरितं विडम्बनं मैत्रेय उवाच सैवं संविदिते भर्त्रामन्मथोन्मथितेन्द्रिया जग्राहवासो ब्रह्मर्षेर्वृषलीविगतत्र वा स विदित्वात् भार्यायास्तं निर्बन्धं विकर्मणि नत्वादिष्टाय रहसीतयाथोपविवेशः अथोपस्पृश्य सलिलं प्राणानायं यवाग्यत ध्याञ्जजापविरजं ब्रह्मज्योतिस्सनातनं तितस्तु व्रीडता तेन क्रमावद्येन भारतोपसंगम्य विप्रर्षि मधो मुख्यभ्यभाषतो दितिरुवाच मामे गर्भमिमं ब्रह्मन् भूतानां ऋषभोऽवधीत रुद्रः पतिर्हि भूतानां यस्य कर्वमङ्घसं नमो रुद्राय महते देवायोग्राय मीडुषे शिवायन्यस्तदण्डाय धृतदण्डाय मन्यवे सनप्रसीदतां भामो भगवानुर्वनुग्रहव्याधस्याप्यनुकम्प्यानां स्त्रीणां देवः सतीपतिः मैत्रेय उवाच स्वसर्गस्याशिषं लोक्यामाशासानां प्रवेपतीं निवृत्तसन्ध्यानियवो भार्यामाह प्रजापति कश्यप उवाच प्रायत्यादात्मनस्ते दोषान् मौहूर्तिकादुतौ मन्यदेशादिचारेण देवानां चातिहेलनात् भविष्यतस्तवा भद्राव भद्रे जाठराधमौ लोकान् सपालान् स्त्रींश्चण्डिमुहुराक्रन्दयिष्यतः प्राणिनां हन्यमानानां दीनानामकृतागसां स्त्रीणां निगृह्यमाणानां कोपितेषु महात्मसु तदा विश्वेश्वरः क्रुद्धो भगवान् लोकभावनो हनिष्यत्यवतीर्यासु यथा द्रीन्शतपर्वतर्गदितिरुवाच वधं भगवता साक्षात् सुनाभो दारवाहुना शासे पुत्रयोर्मह्यम्मा क्रुद्धाद् ब्राह्मणाद् विभो न ब्रह्मदण्डदग्धस्य न भूतभेदस्य च नारकाश्चान् गृह्णन्ति यां यां योनिमसुगतः कश्यप उवाच कृतशोकानुतापेन सद्यः प्रत्यवमर्शनात् भगवत्युरुमानाच्च भवे मय्यपि चादरात् पुत्रस्यैव तु पुत्राणां भवति कस्सतां मतः गास्यन्ति यद्यशः शुद्धं भगवद्यशसा समं योगैर्हेमेव दुर्वर्णं भावयिष्यन्ति साधवो निर्वीराधिभिरात्मानं मच्छीलमनुवर्तितुं यत्प्रसादादिदं विश्वं प्रसीदति यदात्मकं सस्वदृग्भगवान् यस्य तोष्यते दशा स वै महाभागवतो महात्मा महानुभावो महतां महिष्ठः प्रवृद्धभक्त्या ह्यनुभाविताशये निवेश्य वैकुण्ठमिमं विहास्यति अलम्पटशीलधरो गुणाकरो हृष्टः परर्ध्या व्यथितो दुःखितेषु अभूतशत्रुर्जगतः शोकहर्ता नैदाघिकं तापमिवोडुराजः अन्तर्बहिश्चाबलमब्जनेत्रं स्वपूरुषेच्छानुगृहीतरूपं पौत्रस्तव श्रीललनाललामं दृष्टा स्फुरत्कुण्डलमण्डिताननं
मैत्रेय उवाच श्रुत्वा भागवतं पौत्र ममोदतोदितरभृशं पुत्रयोश्च वधं कृष्णाद् विदित्वा सीन्महामनाः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे दितिकश्यपसंवादे चतुर्दशोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। भागवत पाठ में विराजे विद्वानों से करबद्ध प्रार्थना है, कम से कम अपनी वाणी को अवश्य खोलिए। और सस्वर पाठ है ये, इसका अनुसंधान रखते हुए समवेत स्वर में हमारे व्यास के साथ सभी बोलेंगे। कृष्णाय वासुदेवाय देवकी नंदनाय च नंदगोपकुमाराय गोविंदाय नमो नमः। अथ पंचदशोऽध्यायः। मैत्रेय उवाच प्राजापत्यं तु तत्तेजः परतेजोहनन्दितिः दधार वर्षाणि शतं शङ्कमानासुरार्दनात् लोके तेन हता लोके लोकपालाः तौजसः न्यवेदयन् विश्वसृजेध्वान्तव्यतिकरं दिशां देवा ऊचुः तमैतद्विभो वेत्थ संविघ्नाय तवयं वृषं न हि यव्यक्तं भगवतः काले नास्पृष्टवर्त्मनः देवदेव जगद्धातरलोकनाथ शिखामणे परेषामपरेषां त्वं भूतानामसि भाववित् नमो विज्ञानवीर्याय माययेदमुपेयुषे गृहीतगुणभेदाय नमस्ते व्यक्तयोनये ये त्वानन्येन भावेन भावयन्त्यात्मभावनम् आत्मनि प्रोतभुवनं परं सदसदात्मकं तेषां सुपक्वयोगानां जितश्वासेन्द्रियात्मनां लब्धयुष्मत्प्रसादानां न कुतश्चित् पराभवः यस्य वाचा प्रजाः सर्वा गावस्तन्त्येव यन्त्रिताः हरन्ति बलिमा यत्तास्तस्मै मुख्याय ते नमः। सत्वं विधत्स्व शम्भूमन् तमसा लुप्तकर्मणाम् अदभ्रतयया दृष्ट्या आपन्नानरहसीक्षितम् एष देवदितेर्गर्भ ओजः काश्यपमर्पितं दिशस्तिमिर्यन् सर्वावर्धतेऽग्निर्वैधसी। मैत्रेय उवाच सप्रहस्य महाबाहो भगवान् शब्दगोचरः प्रत्याचष्टात्मभूर्देवान् प्रीणन् रुचिरया गिरा ब्रह्मोवाच मानसा मे सुता युष्मत्पूर्वजाः सनकादयः चेरुर्विहाय सालोकान् लोकेषु विगतस्पृहाः त एकदा भगवतो वैकुण्ठस्यामलात्मनः यजुर्वैकुण्ठनिलयं सर्वलोकनमस्कृतं वसन्ति यत्र पुरुषाः सर्वे वैकुण्ठमूर्तयो ये निमित्तनिमित्तेन धर्मेणाराधयन् हरिं यत्र चाध्यपमानास्ते भगवान् शब्दगोचरः सत्वं विष्टभ्यविरजं स्वानां नो मृडयन् वृष यत्र नैश्रेयसं नाम वनं कामदुघैर्द्रुमैः सर्वऋतुश्रीभिर्बिभ्राजत् कैवल्यमिव मूर्तिमत् वैमानिकाः सललनाश्चरितानि यत्र गायन्ति लोकशमलक्षपणानि भर्तुः अन्तर्जलेन विकसन् मधुमाधवीनां गन्धेन खण्डितधियोऽप्यनिलं क्षिपन्तः पारावतान्यभृतसारसचक्रवाक दात्यूह हंस शुकतित्तिर्बर्हिणां यः कोलाहलो विरमते चिरमात्रमुच्चैर्भृङ्गाधिपे हरिकथामिव गायमाने मन्दारकुन्दकुरबोत्पलचम्पकार्ण पुन्नागनागबकुलाम्बुजपारिजाताः गन्धैर्चिते तुलसिकाभरणेन तस्या यस्मिंस्तपः सुमनसो बहुमानयन्ति यत्सङ्कुलं हरिपदानतिमात्रदृष्टैर्वैदूर्यमारकतहेममयैर्विमानैः येषां बृहत्कटितटाः स्मितशोभिमुख्यः कृष्णात्मनां नरज आदधुरुत्स्मयाद्यैः श्रीरूपिणी क्वणयति चरणारविन्दम् लीलाम्बुजेन हरिसद्मनिमुक्तदोषा संलक्ष्यते स्फटिककूड्य उपेतहेम्नि सम्मार्जतीव यदनुग्रहणेऽन्ययत्नः
वापीषु विद्रुमतटास्वमलामृताप्सु प्रेष्यान्विता निजवने तुलसीभिरीशम् अभ्यर्चति स्वलकमुन्नसमीक्षवक्त्रम् उच्छेषितं भगवतेत्यमताङ्गयच्छ्रीः यन्न व्रजन्त्यघभिदोरचनानुवादात् शृण्वन्ति येऽन्यविषयाः कुकथामतिघ्नीः यास्तु श्रुताहत भगैर्नृभिरात्तसारास्तांस्तान् क्षिपन्त्यशरणेषु तमस्सु हन्त येभ्यर्थितामपि च नो नृगतिं प्रपन्ना ज्ञानं च तत्त्वविषयं सह धर्म यत्र नाराधनं भगवतो वितरन्त्यमुष्य सम्मोहिता विततयावत माययाते यच्च व्रजन्त्यनिमिषा वृषभानुवृत्त्या दूरे यमायुपरिणः स्पृहणीयशीलाः भर्तुर्मिथस्सु यशसः कथनानुराग वैक्लव्यबाष्पकलया पुलकीकृताङ्गाः तद्विश्वगुर्वधिकृतं भुवनैकवन्द्यं दिव्यं विचित्रविबुधाग्र्यविमानशोचिः आपुः परां मुदमपूर्वमुपेत्य योग मायाबलेन मुनयः तदतो विकुण्ठं तस्मिन्नतीत्य मुनयः षडसज्जमानाः कक्षाः समानवयसावथ सप्तमायां देवावचक्षति गृहीतगदौ परार्ध्य केयूरकुण्डलकिरीटविटङ्कवेशौ मत्तद्विरेफवनमालिकया निवीतौ विन्यस्तयासितचतुष्टयबाहुमध्ये वक्त्रं भ्रुवाकुटिलया स्फुटनिर्गमाभ्यां रक्तेक्षणेन च मनाग्रभसं दधानौ द्वारये तयोर्निविशतोरपृष्ट्वा पूर्वा यथा पुरटवज्रकपाटिकायाः सर्वत्र ते विषमया मुनयः स्वदृष्ट्या ये सञ्चरन्त्यविहता विगताभिशङ्काः तान्वीक्ष्य वातरशनांश्चतुरः कुमारान् वृद्धान् दशार्धवयसो विदितात्मतत्त्वान् वेत्रेण चास्खलयताम् अतदर्हणांस्तौ तेजो विहस्य भगवत्प्रतिकूलशीलौ ताभ्यां मिषत्स्वनिमिषेषु निषिध्यमानाः स्वर्हत्तमा ह्यपि हरेः प्रतिहारपाभ्याम् ऊचुः सुहृत्तमदिदृक्षितभङ्ग ईषत् कामानुजेन सहसा तौ पप्लुताक्षाः मुनय ऊचुः को वामिहैत्य भगवत्परिचर्ययोच्चैस्तद्धर्मिणां निवसतां विषमस्वभावः तस्मिन् प्रशान्तपुरुषे गतविग्रहे वां को वात्मवत्कुहकयोः परिशङ्कनीयः न हि यन्तरं भगवतीः समस्तकुक्षावात्मानमात्मनि नभो नभसीव धीराः पश्यन्ति यत्र युवयोः सुरलिङ्गिनोः किं व्युत्पादितं ह्युदरभेदि भयं यतोऽस्य ततमाम् अमुष्य परमस्य विकुण्ठभरतु कर्तुं प्रकृष्टमिह धीमहि मन्दधीभ्यां लोकानितो व्रजतमन्तर्भावदृष्ट्या वापि शस्त्रज इमे रिपवोश्च यत्र तेषामितीरितमुभावधार्य घोरं तं ब्रह्मदण्डमनिवारणमस्त्रपूगैः सद्यो हरेरनुचरावुर्बिभ्यतस्तदपादग्रहावपततामतिकातरेण भूयादघोनि भगवद्भिरकार्यदण्डो यो नो हरेत सुरहेलनमप्यशेषं मावोनुतापकलया भगवत्स्मृतिघ्नो मोहो भवेदिह तु नो व्रजतो रथोध एवं तदैव भगवानरविन्दनाभस्वानां विबुध्य सदतिक्रममार्य हृद्यः तस्मिन् यजौ परमहंसमहामुनीनामन्वेषणीय चरणौ चलयन् सह श्रीः तं त्वागतं प्रतिहृतोपयकं सुपं विस्ते चक्षताक्षविषयं स्वसमाधिभाग्यं हंसश्रियोर्विजनयोः शिवायुलोलच्छुभ्रातपत्रशशिकेसरशीकराम्बं कृत्सनप्रसादसुमुखं स्पृहणीयधाम स्नेहावलोककलया हृदसंस्पृशन्तं श्यामे वृथावर्षशोभितया श्रिया स्वश्चूडामणिं सुभगयन्तमिवात्मधिष्ण्यं पीतांशुके पृथुनितं विनिविस्फुरन्त्या काञ्चियालिभिर्विरुतया वनमालया च वल्गुप्रकोष्ठवर्यं विनिता सुदांसे विन्यस्तहस्तमितरेण धुनानमब्जं विद्युत्क्षिपन्मकरकुण्डलमण्डनार्ह गण्डस्थलोन्नसमुखं मणिमत्किरीटं दोर्दण्डषण्डपिबरे हरतापरार्ध्यहारेण कन्धरगतेन च कौस्तभेन अत्रोपसृष्टमिति चोत्स्मितमिन्दिरायाः सानां धिया विरचितं बहुसौष्ठवाढ्यं मह्यं भवस्य भवतां च भजन्तमङ्गं नेमुर्निरीक्ष्य न वितृप्तदृशो मुदाकैः तस्यारविन्दनयनस्य पदारविन्द किञ्जल्कमिश्रतुलसीमकरन्दवायुः अन्तर्गतः स्वविवरेण चकार तेषाम्
संक्षोभमक्षरजुषामपि चित्ततन्वोः ते वा अमुष्यवदनासितपद्मकोश मुदवीक्ष्य सुन्दरतराधरकुन्दहासं लब्धाशिषः पुनरवेक्ष्य तदीयमङ्घ्रि द्वन्द्वं नखारुणमडिश्रयणं निदध्युः पुंसां गतिं मृगयतामिह योगमार्गैर्ध्यानास्पदं बहुमतं नयनाभिरामं पौंस्नं वपुरदर्शयानमनन्यसिद्धैः रौत्पत्तिकैः समगृणन् युतमष्टभोगैः कुमाराऊचुः योऽन्तर्हितो हृदि गतोऽपि दुरात्मनां त्वं सोऽद्यैव नो नयनमूलमनन्तराद्धः यर्ह्येव कर्णविवरेण गुहां गतो नः पित्रानुवर्णितरः भवदुद्भवेन तं त्वां विनाम भगवन् परमात्मतत्त्वं सत्त्वेन सम्प्रतिरतिं रचयन्तमेषां यत्तेन तापविदितैर्दृढभक्तियोगैरुद्ग्रन्थयो हृदि विदुर्मुनयो विरागाः नात्यन्तिकं विगणयन्त्यपि ते प्रसादं किन्त्वन्यदर्पितभयं भ्रुव उन्नयैस्ते येऽङ्गत्वदङ्घ्रिशरणा भवतः कथायाः कीर्तन्यतीर्थयशसा कुशलारसज्ञाः कामं भवस्ववृजिनैर्निरयेषु नस्तात् चेतोलिवद्यदि नुते पदयोरमेत वाचश्च नस्तुलसिवद्यति यदि ते शोभाः पूर्येत ते गुणगणैर्यदि कर्णरन्ध्रः प्रादुश्चकर्थयदिदं पुरुहूतरूपं तेनेश निर्वृतिमवापुरलं दृशो नः तस्मा इदं भगवते नम इद्विधेम यो नात्मनां दुर्हृदयो भगवान् प्रतीतः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे जयविजययोः सनकादिशापो नाम 15. कृष्णा